ஏதயைவேந்திரஸ் அசுரான் பரிவிருஷ்யதி ஏதயைவேந்திரஸ்ஸலாப்ரிக்யாஸஹ அசுரான் பரிவிருஷ்யதி ப்ரித்திவ்யகும் ப்ரித்திவ்யகும் சுமதி தாமன்வவ ஸ்திதஸ்
तामन्ववस्थितस् संवत्सरो नैवं विदुषाचार्यान् देवासिनौ
नैवं विदुषाचार्यान् देवासिनो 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 अन्योन्यस्मै द्रुह्याताम् अन्योन्यस्मै द्रुह्याताम् नैवं विदुषाचार्यान् देवासिनो अन्योन्यस्मै द्रुह्याताम् यो द्रुह्यति भ्रश्यते स्वर्गाल् लोकात् भ्रश्यते स्वर्गाल् लोकात्
ఇత్రితు మండలాని యో ద్రుహ్యతే భ్రశ్యతే స్వర్గాల్లోకాన్ ఇత్రితు మండలాని యో ద్రుహ్యతే భ్రశ్యతే స్వర్గాల్లోకాత్ ఇత్రితు మండలాని నైవం విదుషాచార్యాన్ దేవాసినో అన్యోన్యస్మై ద్రుహ్యాదా యో ద్రుహ్యతే భ్రశ్యతే స్వర్గాల్లోకాత్ ఇత్రితు మండలాని
सूर्यमण्डलान्याख्यायिकाः अत ऊर्ध्वपुंसनिर्वचनाः सूर्यमण्डलान्याख्यायिकाः अत ऊर्ध्वपुंसनिर्वचनाः सूर्यमण्डलान्याख्यायिकाः अत ऊर्ध्वपुंसनिर्वचनाः आरोगो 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 भ्राजः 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 पटरः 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 पतङ्गः पटरः पतङ्गः पटरः पतङ्गः पटरः पतङ्गः पटरः पतङ्गः पटरः पतङ्गः आरोगो भ्राजः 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 पटरः पतङ्गः स्वर्णरो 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 ज्योतिषी स्वर्णरो ज्योतिषी स्वर्णरो ज्योतिषी स्वर्णरो ज्योतिषी स्वर्णरो ज्योतिषीमान स्वर्णरो ज्योतिषीमान स्वर्णरो ज्योतिषीमान स्वर्णरो ज्योतिषीमान विभासः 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 मान विभासः मान विभासः ज्योतिषीमान विभासः ज्योतिषीमान विभासः स्वर्णरो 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 ज्योतिषीमान विभासः आरोगो भ्राजः पटरः पतङ्गः स्वर्णरो ज्योतिषीमान विभासः आरोगो भ्राजः पटरः पतङ्गः स्वर्णरो ज्योतिषीमान विभासः आरोगो भ्राजः पटरः पतङ्गः स्वर्णरो ज्योतिषीमान विभासः
सूर्यमण्डलान्याख्यायिकाः अत ऊर्ध्वगुं स निर्वचनाः आरोगो भ्राजः पटरः पतङ्गः स्वर्णरो ज्योतिषीमानः विभासः एतयैवेन्द्रः सला वृक्या सह असुरान् परिवृश्चति पृथिव्यगुंशुमति तामन्वस्थितः संवत्सरो दिवम् च नैवम् विदुषाचार्यान् देवासिनो अन्योन्यस्मै द्रुह्याताम् यो द्रुह्यते पश्यते स्वर्गाल्लोकात् इत्रितुमण्डलानि सूर्यमण्डलान्याख्यायिकाः अत ऊर्ध्वगुंस निर्वचनाः आरोगो व्राजः पटरः पतङ्गः स्वर्णरो ज्योतिषीमान विभासः एत एवेन्द्रः सला वृक्या सह असुरान् परिवृश्चते पृथिव्यगुं शुमति तामन्ववस्थितः संवत्सरो दिवं च नैवं विदुषाचार्यान्ते वासिनो अन्योन्यस्मै द्रुह्याताम् यो द्रुः यति पश्यते स्वर्गाल्लोकात् इत्रितुमण्डलानि सूर्यमण्डलान्याख्यायिकाः अत ऊर्ध्वगुं स निर्वचनाः आरोगो भ्राजः पटरः पतङ्गः स्वर्णरो ज्योतिषीमान विभासः एतयैवेन्द्रः सला वृक्या सह असुरान् परिवृश्चति पृथिव्यगुं शुमति तामन्ववस्थितः संवत्सरो दिवं च नैवं विदुषाचार्यान् देवासिनो अन्योन्यस्मै द्रुह्याताम् यो द्रुह्यते भ्रश्यते सर्गाल्लोकात् इत्रितुमण्डलानि सूर्यमण्डलान्याख्यायिकाः अत ऊर्ध्वगुं स निर्वचनाः आरोगो भ्राजः पटरः पतङ्गः स्वर्णरो ज्योतिषीमान विभासः ॐ शान्तिः शान्तिः शान्तिः।